नः नो देहि देहीति इत्याह आहाग्निः अग्निर्वै वा अन्नपतिः अन्नपतिः सः अन्नपतिरित्यन्नपतिः स एवास्मै अस्मान्नम् अन्नम् प्रयच्छति यच्छत्यनमीवस्य अनमीवस्य शुष्मिणः शुष्मिण इति इत्याह आहायक्ष्मस्य अयक्ष्मस्येति इति वावैतत् एतदाह आह प्रदातारम् प्रदातारम् तारिषः प्रदातारमिति प्रदातारम् तारिष ऊर्जन्नः नो देहि देहि द्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पद इति चतुःपदे इत्याह आशिषम् आशिषमेव आशिषमित्याशिषम् एतामा आशास्ते शास्तबुद् उत्वा विश्वे देवाः देवाग्नि इत्याह आह प्राणाः प्राणा वै प्राणा इति प्राणाः वै विश्वे देवाः देवाः प्राणैरेव प्राणैरिति प्राणैः एनमुद्यच्छते अग्ने भरन्तु चित्तिभिः चित्तिभिरिति चित्तिभिः इत्याह आह यस्माएवैनम् येनम् चित्तायोद्यच्छते तेन उद्यच्छत इत्युदयच्छते तेनैव एवैनम् येन गुंसम् समर्थयति अर्धयति चतस्रुभिरिति चतस्रुभिः आसादयति सादयति चत्वारि छन्दागुंसि छन्दोभिरेव छन्दोभिरिति छन्दःभिः एवादिच्छन्दसा अतिच्छन्दसोत्तमया अतिच्छन्दसेत्यति छन्दसा उत्तमया वष्म उत्तमयेत्युत्तमया वष्म वै वा एषा छन्दसा यदतिच्छन्दाः अतिच्छन्दा वष्म अतिच्छन्दा इत्यति छन्दाः वष्मैव एवैनम् येन समानानाम् करोति सद्वती भवति सद्वतीति सद्वती भवति सत्त्वमेव सत्त्वमिति सत्त्वम् एवैनम् येनम् गमयति प्रेत इदग्ने ज्योतिष्मान् याहीति इत्याह आह ज्योतिः ज्योतिरेव अस्मिन् दधाति
दधाति तनुवा तनुवा वै वा एषः एष हिनस्ति हिनस्ति यगुं हिनस्ति हिनस्ति मा हिगुंसीः हिगुंसीस्तनुवा तनुवा प्रजाः प्रजा इति प्रजाः इत्याह आह प्रजाभ्यः प्रजाभ्य एव प्रजाभ्य इति प्रजाभ्यः एवैनम् एनगुं शमयति शमयति रक्षागुंसि रक्षागुंसि वै वा एतद्यज्ञम् यज्ञगुं सचन्दे सचन्दे यदनः अनवुत्सर्जति उत्सर्जत्यक्रन्दते उत्सर्जतीत्युत्सर्जति अक्रन्ददिति इत्यान्वाः आह रक्षसामपहत्यै अपहत्या मनसा अपहत्या इत्यपहत्यै मनसा वहन्ति वहन्त्यपचितिम् अपचितिमेव अपचितिमित्यपचितिम् एवास्मिन् अस्मिन् दधाति तस्मादनस्वी अनस्वी च रथी चातिथीनाम् अतिथीनामपचिततमौ अपचिततमावपचितिमान् अपचिततमावित्यपचिततमौ अपचितिमान् भवति अपचितिमानित्यपचितिमान् भवति यः य एवं वेद समिधाग्निम् समिधेति संविधा अग्निम् दुवस्यतेति इति घृतानुषिक्तामवसिते घृतानुषिक्तामिति घृत अनुषिक्ताम् अवसिते समिधम् अवसित इत्यवसिते समिधमिति संविधम् आदधाति दधाति यथातिथये अतिथय आगताय सर्पिष्वत् आगतायेत्यागताय सर्पिष्वदातिथ्यम् आतिथ्यम् क्रियते तादृगेव तद्गायत्र्या ब्राह्मणस्य गायत्रः गायत्रो हि ब्राह्मणः ब्राह्मणस्तृष्टुभा राजन्यस्य त्रैष्टुभः त्रैष्टुभो हि राजन्यः राजन्योऽप्सु भस्म अप्सित्यपेषु भस्म प्रवेशयति वेशयत्यप्सु योनिः अप्सु योनिर्वै अप्सु योनिरित्यप्सु योनिः वा अग्निः स्वामेव एवैनम् योनिम् गमयति तिसृभिरिति तिसृभिः प्रवेशयति वेशयति त्रिवृद्वै त्रिवृदिति त्रिवृद् वा यावानेव एवाग्निः अग्निस्तम् तम् प्रतिष्ठाम् गमयति प्रतिष्ठामिति प्रतिष्ठाम् गमयति परा वै वा एषोऽग्निम् वपति
अपतियः योऽप्सु अप्सु भस्म अप्सृत्यपसु भस्म प्रवेशयति ज्योतिष्मतीभ्याम् प्रवेशयतीति प्रवेशयति ज्योतिष्मतीभ्यामव अवदधाति दधाति ज्योतिः ज्योतिरेव एवास्मिन् अस्मिन् दधाति दधाति द्वाभ्याम् प्रतिष्ठित्यै परा प्रतिष्ठित्या इति प्रतिष्ठित्यै परा वै वा एषः एषम् प्रजाम् पशून् प्रजामिति प्रजाम् पशून् वपति यः योऽप्सु अप्सु भस्म अप्सृत्यपसु भस्म प्रवेशयति पुनः प्रवेशयतीति प्रवेशयति पुनरूर्जा ऊर्जा सह रय्येति इति पुनरुदैति उदैति प्रजा उदैतीत्युत ऐति प्रजामेव प्रजामिति प्रजाम् एव पशूनात्मन् धत्ते पुनस्त्वादित्या रुद्राः वसवः समिन्धता इन्धतामिति आहैताः एता वै वा एतम् देवता अग्रे समयीन्धत ताभिरेव एवैनम् समिन्धे इन्धे बोधा सः बोधीति उपतिष्ठते बोधयत्येव एवैनम् तस्मात् सुप्त्वा प्रजा इति प्रजाः प्रबुध्यन्ते यथास्थानमिति यथास्थानम् उपतिष्ठते तस्मात् यथास्थानम् पशवः यथास्थानमिति यथास्थानम् पशवः तिष्ठन्त इति तिष्ठन्ते यावती वै पृथिवी तस्यै यमः आधिपत्यमित्याधिपत्यम् पर्याय यः यो वै यमम् देवयजनमस्याः देवयजनमिति देवयजनम् अस्यानिर्याच्याग्निम् अनिर्याच्येत्यनिः याच्य अग्निम् चिनुते यमायैनम् येन गुंसः स चिनुते अपेर इत्यध्यवसाययति
अध्यवसाययति यमम् अध्यवसाययतीत्यधि अवसाययति यममेव एव देवयजनम् देवयजनमस्यै देवयजनमिति देवयजनम् अस्यै निर्याज्य निर्याज्यात्मने निर्याज्येति आत्मनेऽग्निम् अग्निम् चिनुते चिनुत इष्वग्रेण इष्वग्रेण वै इष्वग्रेणेतीषु अग्रेण वा अस्या अनावृतम् अनावृतमिच्छन्दः अनावृतमित्यनावृतम् इच्छन्दो नाविन्दन् अविन्दन्ते ते देवाः देवा एतद्यजुः यजुरपश्यन् अपश्यन्नप अपेद इतेति इति यत् यदेतेन एतेनाध्यवसाययति अध्यवसाययत्यनामृते अध्यवसाययतीत्यधि अवसाययति अनामृत एव अनामृत इत्यनामृते एवाग्निम् अग्निम् चिनुते चिनुत उद्धन्ति हन्ति यत् यदेव देवास्याः अस्या अमेध्यम् तदप अपहन्ति हन्त्यपः अपोव अवोक्षति उक्षति शान्ति शान्त्यै सिकताः सिकतानि निवपति वपन्त्येतत् एतद्वै वा अग्नेर्वैश्वानरस्य रूपम् रूपकम् रूपेणैव एव वैश्वानरमव अवरुन्धे रुन्ध ऊषान्नि निवपति वपति पुष्टिः पुष्टिर्वै वा एषा प्रजननं यत् प्रजननमिति प्रजननं यदूषाः पुष्ट्यामेव एव प्रजननेऽग्निम् प्रजनन इति प्रजनने अग्निम् चिनुतेऽथो अथो संज्ञाने अथो इत्यथो संज्ञान एव संज्ञान इति संज्ञाने एव संज्ञानम् संज्ञानगम् हि संज्ञानमिति संज्ञानम् पशूनां यदूषाः ऊषाद्यावा पृथिवी सह द्यावा पृथिवी इति द्यावा पृथिवी सहास्तान्ते ते वियति ते वियति अब्रूदाम् वियति इति वियति अब्रूदामस्तु अस्त्वेव एव नौ सह यज्ञियमिति इति यदमुष्या यज्ञियमासीत्
तत् अस्यामदधात् अदधात्ते तऊषाः ऊषा अभवन् यत् यदस्याः अस्याः यज्ञियमासीत् तदमुष्यामदधात् अदधात् तदधः अधश्चन्द्रमसि कृष्णमूषान् निवपन्नदः निवपन्निति निवपन् अदो ध्यायेद्यावा पृथिव्योरेव द्यावा पृथिव्योरिति द्यावा पृथिव्योः एव यज्ञियेऽग्निम् अग्निम् चिनुतेयम् अयगुंसः सो अग्निरिति विश्वामित्रस्य सूक्तम् विश्वामित्रस्येति विश्वामित्रस्य सूक्तम् भवति सूक्तमिति सूक्तम् भवत्येतेन वै विश्वामित्रः विश्वामित्रोऽग्नेः विश्वामित्र इति विश्वामित्रः अग्नेः प्रियम् धामा वा अरुन्धाग्नेः अग्नेरेव एतेन प्रियम् धामा वा अवरुन्धे छन्दोभिरिति छन्दः वै देवाः सुवर्गम् लोकमिति सुवहागम् लोकमायन् चतस्रः प्राचीरुप उपदधाति चत्वारि छन्दागुंसि छन्दोभिरेव छन्दोभिरिति छन्दः एव तद्यजमानः सुवर्गम् लोकमिति सुवहागम् लोकमेधि एति तेषाम् सुवर्गम् लोकमिति सुवहागम् लोकम् यताम् दिशः समव्रीयन्त ते द्वे पुरस्तात् द्वे पुरस्तात् समीची इति समीची उपदधत अधधत द्वे पश्चात् द्वे पश्चात् समीचीताभिः समीची इति समीची आभिर्वै ते दिशो दृगुंहन् यद्वे पुरस्तात् द्वे पुरस्तात् समीची उपदधाति समीची इति समीची उपदधाति द्वे उपदधातीत्युपदधाति द्वे पश्चात् द्वे पश्चात् समीची
दिशाम् समीची इति समीची दिशाम् विधृत्यै विधृत्या अथो विधृत्या इति विधृत्यैः अथो पशवः अथो इत्यथो पशवो वै छन्दागुंसि छन्दागुंसि पशून् पशूनेव एवास्मै अस्मै समीचः समीचो दधाति दधात्यष्टौ उपदधाति दधात्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रः गायत्रोऽग्निः अग्निर्यावान् यावानेव एवाग्निः अग्निस्तं तञ्चिनुते चिनुतेष्टौ उपदधाति दधात्यष्टाक्षरा अष्टाक्षरा गायत्री अष्टाक्षरेत्यष्टा अक्षराः गायत्री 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 सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमञ्जसा अञ्जसा वेद वेद सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञाद्यै प्रज्ञाद्यै त्रयोदश प्रज्ञाद्यायै प्रज्ञाद्यै त्रयोदश लोकम् भृणाः त्रयोदशेति त्रयः दश लोकम् भृणा लोकम् भृणा इति लोकम् भृणाः उपदधाति दधात्येकविंशतिः एकविंशतिः स्वम् एकविंशतिरित्येकविंशतिः सम्पद्यन्ते पद्यन्ते प्रतिष्ठा प्रतिष्ठा वै प्रतिष्ठेति प्रतिष्ठा वा एकविंशः एकविंशः प्रतिष्ठा एकविंश इत्येकविंशः प्रतिष्ठा गार्हपत्यः प्रतिष्ठेति प्रतिष्ठा गार्हपत्यरेकविंशस्य गार्हपत्य इति गार्हपत्यः एकविंशस्यैव एकविंशस्येत्येकविंशस्य एव प्रतिष्ठाम् प्रतिष्ठाम् गार्हपत्यम् प्रतिष्ठामिति प्रतिष्ठाम् गार्हपत्यमनो गार्हपत्यमिति गार्हपत्यम् अनुप्रति प्रतिष्ठति तिष्ठति प्रति प्रत्यग्निम् अग्निम् चिक्यानः चिक्यानस्तिष्ठति तिष्ठति यः एवम् वेद वेद पञ्चचिदीकम् चिन्वीत पञ्चचिदीकमिति पञ्चचिदीकम् चिन्वीत प्रथमम् चिन्वाणः चिन्वाणः पान्तः पान्तो यज्ञः यज्ञः पान्ताः पान्ताः पशवः पशवो यज्ञम् यज्ञमेव एव पशून् पशूनव अवरुन्धे रुन्धे त्रिचिदीकम् चिन्वीत त्रिचिदीकमिति त्रिचिदीकम् चिन्वीत तृतीयम् चिन्वाणः चिन्वाणस्त्रयः त्रय इमे लोका
एकचितीकम् चिन्वीत एकचितीकमित्येकचितीकम् चिन्वीत तृतीयम् चिन्वानः एकधा वै एकधेत्येकधा वै सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवर्गः लोक एकवृता एकवृतैव एकवृतेत्येकवृता एव सुवर्गम् लोकम् सुवर्गमिति सुवर्गम् लोकमेधि एधि पुरीषेणाभि अभ्यूहति ऊहति तस्मात् मागुंसेनास्थि अस्ति छन्नन् दुष्कर्मा भवति दुष्कर्मेति दुःचर्मा भवति यः एवं वेद पञ्चचितयः चितयो भवन्ति पञ्चभिः पुरीषैः पञ्चभिः पुरीषैरभि अभ्यूहति ऊहति सम्पद्यन्ते दशाक्षराभिराट् दशाक्षरे दश अक्षराः विराडन्नम् विराडिति विराट् अन्नम् विराट् विराजी विराडिति विराट् विराज्येव विराजीति विराजी अन्नाद्ये प्रति अन्नाध्यैत्यन्नाद्ये प्रतिष्ठति तिष्ठति वै हेतौ द्विषाधेयः विषाधे इति द्विषाधे यश्च पुराग्निः अग्निर्यः यश्च चोखायाधुंसम् समितम् इदमिति इति चतस्रभिः चतस्रभिरिति चतस्रभिः सन्मि निवपति चत्वारि छन्दागुंसि खलु वै अग्नेः प्रिया तनोः प्रियैव एवैनौ शास्ति समितम् इदमिति इत्याह तस्मात् ब्रह्मणा क्षत्रमनिषं समेधि यत्संयुज्य विहरति संयुज्येति संयुज्य विहरति तस्मात् विहरतीति विहरति तस्मात् ब्रह्मणा क्षत्रम् येधि ऋतुभिः वा एतम् दीक्षयन्ति सः स ऋतुभिः
ऋतुभिः ऋतुभिरेव ऋतुभिरिद्धृतुभिः एव विमुच्यः विमुच्यो माता विमुच्य इति विमुच्यः मातेव इव पुत्रं पृथिवी पुरीष्यमिति इत्याह आहत्पुभिः ऋतुभिरेव ऋतुभिरिद्धृतुभिः एवैनं दीक्षयत्वत्पुभिः ऋतुभिरिद्धृतुभिः मुञ्चति वैश्वानर्या शिक्यमा आदत्ते दत्ते स्वदयद्येव एवैनत् येनैरहति कृष्णाः नैरहतिरिति नैः तिस्रस्तुषपक्वा भवन्ति तुषपक्वादिति तुषाभक्वा भवन्ति निरृद्ध्यै निरृद्ध्या इति निरृद्ध्यै वा एतद्भागधेयम् यत् भागधेयमिति भागधेयम् यत्तुषा निरृत्यै रूपम् निरृद्ध्या इति निरृत्यै रूपम् कृष्णकम् रूपेणैव एव निरृतिम् निरवधयते निरवधयत इति निः अवधयते इमान् विषयन्ति यन्त्येषा वै निरृत्यै निरृद्ध्या इति निरृत्यै स्वायामेव दिशि निरृतिम् निरवधयते निरृतिमिति निरृतिम् निरवधयते स्वकृते निरवधयत इति निः अवधयते स्वकृत इति स्वकृते इति न उपदधाति प्रदरे वा प्रदर इति प्रादरे वैतत् एतद्वै निरृत्या आयतनम् निरृत्या इति निरृत्या आयतनग्स्वे आयतनमिद्यायतनम् आयतने निरृतिम् आयतन इत्यायतने निरृतिम् निरवधयते निरृतिमिति निरृतिम् निरवधयते शिक्यम् निरवधयत इति निः अवधयते उपदधाति तथापि नैरृतः नैरृतो वै नैरृत इति नैरृतः वै पाशः साक्षादेव साक्षादिति साक्षात् एवैनम् निरृतिभाषान्मुञ्चति निरृतिभाषादिति निरृतिभाषात् मुञ्चति तिस्र उपदधाति
तथापि त्रेधा विहितः त्रेधा विहितो वै त्रेधा विहित इति त्रेधा विहितः वै पुरुषः पुरुषो यावान् यावानेव एव पुरुषः पुरुषस्तस्मात् तस्मान् निरृतिमव निरृतिमिति निरृतिम् अवयजते यजते पराची उपदधाति कान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय